धीमहि धियो यो नः प्रचोदयात्। पवित्रीकरणम्। ॐ अपवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा यः स्मरेत् पुण्डरीकाक्षं स बाह्याभ्यन्तरः शुचिः। ॐ पुनातु पुण्डरीकाक्षः पुनातु पुण्डरीकाक्षः पुनातु चन्दनधारणम्। ॐ चन्दनस्य महत्पुण्यं पवित्रं पापनाशनम् आपदां हरते नित्यं लक्ष्मीस्तिष्ठति सर्वदा लक्ष्मीस्तिष्ठति सर्वदा। पृथ्वीपूजनम्। ॐ ॐ पृथ्वी त्वया धृता लोका देवी त्वं विष्णुना धृता त्वं च धारय मां देवी पवित्रं कुरु चासनम्। ॐ पृथ्वी माताय नमः। आवाहयामि स्थापयामि ध्यायामि ततो नमस्कारं करोमि। ସବୁ ଭାଇ ଭଉଣୀ ମାନେ ଧ୍ୟାନ ଦେବେ। ବର୍ତ୍ତମାନ ମାନେ ଆମମାନେ ଗୋଟେ ଏକ୍ସପେରିମେଣ୍ଟ କରୁଛନ୍ତି କମ ସମୟରେ ଯଜ୍ଞ କରିବା ପାଇଁ, ତେଣୁ ଧ୍ୟାନ ଦେବେ। ବର୍ତ୍ତମାନ ଗୁରୁ ଆହ୍ୱାନ ପାଇଁ ହାତରେ ଟିକେ ଫୁଲ ଚାଉଳ ଆମେ ସମସ୍ତେ ନେବା। ॐ गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुरेव महेश्वरः गुरुरेव परब्रह्मा तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। मातृवत् लालयित्री च पितृवत् मार्गदर्शिका नमोऽस्तु गुरुसत्तायै श्रद्धा प्रज्ञायुतां जया। ॐ श्री गुरवे नमः। आवाहयामि स्थापयामि ध्यायामि ततो नमस्कारं करोमि। वेदमाता देवमाता गायत्री माताଙ୍କର ଆହ୍ୱାନ କରିବା। ॐ आयातु वरदे देवी त्र्यक्षरे ब्रह्मवादिनी गायत्री छन्दसां मातः ब्रह्मयोने नमोऽस्तु ते। ॐ श्री गायत्री देव्यै नमः। आवाहयामि स्थापयामि ध्यायामि ततो नमस्कारं करोमि। हाथ जोडिकरी नमस्कार करिवा। ॐ स्तुता मया वरदा वेदमाता प्रचोदयन्तां पावमानि द्विजानां आयुः प्राणं प्रजां पशुं कीर्तिं द्रविणं ब्रह्मवर्चसं मायं दत्त्वा व्रजत ब्रह्मलोकम्। ॐ सदेभ्यो देवेभ्यो नमः। आवाहयामि स्थापयामि जलं गन्धाक्षतं पुष्पाणि धूपं दीपं नैवेद्यं समर्पयामि ततो नमस्कारं करोमि। ॐ नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुहाय सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटि युगधारिणे नमः। सहस्रकोटि युगधारिणे नमः। स्वस्ति वाचन करूया। अग्नि स्थापनम्। ॐ भूर्भुवः स्वर्द्यौरिव भुम्ना पृथिवीव वरिम्ना तस्यास्ते पृथिवी देवयजनि। दृष्टेयग्निमन्नादमन्नाद्यायादधि अग्निं दूतं पुरोदधि हव्यवाहमुपब्रुवे देवा आशादयादिह। ॐ अग्नये नमः। अग्निम् आवाहयामि स्थापयामि ध्यायामि जलं गन्धाक्षतं पुष्पाणि धूपं दीपं नैवेद्यं समर्पयामि। गायत्री स्तवनम। ଏଥର ସମସ୍ତେ ହାତ ଯୋଡ଼ିକିରି ଗାୟତ୍ରୀ ସ୍ତବନ କରିବା, ସବିତା ଦେବତାଙ୍କୁ ପ୍ରାର୍ଥନା କରିବା। ହେ ସବିତା ଦେବତା, ଆପଣ ଦୁଃଖ ନାଶକ, ପାପ ନାଶକ, ଆମର ସମସ୍ତ ପାପକୁ ନାଶ କରି ଆମକୁ ପାବନ ବନାନ୍ତୁ, ପବିତ୍ର କରନ୍ତୁ। ଏଇ ଭାବନାରେ ଗାୟତ୍ରୀ ସ୍ତବନ ଆମେ ସମସ୍ତେ କରିବା। ॐ यन्मण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं काले सरोहाक्षयकारं च पुरा तुमां पुरा तुमां तत्सवितुर्वरेण्यं यन्मण्डलं देवगणैः सुपूजितं विप्रैः मानवमूर्तिपूजितं तं देवदेवं प्रणमामि भर्गं पुरा तुमां तत्सवितुर्वरेण्यं पुरा तुमां तत्सवितुर्वरेण्यं। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्री इदं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। इदं गायत्री इदं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्री इदं नमः। महामृत्युंजय मंत्रमूर्तिः। ଅଖିଳ ବିଶ୍ୱ ଗାୟତ୍ରୀ ପରିବାରର ଉଜ୍ଜଳ ଭବିଷ୍ୟ ମଙ୍ଗଳ କାମନା ସହିତ ମହାମୃତ୍ୟୁଞ୍ଜୟ ମନ୍ତ୍ରରେ 5 ଆହୁତି ପ୍ରଦାନ କରିବା। ଏଥର ଆହୁତି ପାଇଁ ଆମେ ପ୍ରସ୍ତୁତ ହେବା। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात् स्वाहा। इदं महामृत्युञ्जयाय ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात् स्वाहा। इदं महामृत्युञ्जयाय नमः। करुणा कोई विनाश करो द्वितीय आहुति। ॐ विनाविद्यः किर्मिहन्तुरश्मिभिः ये अन्तः किर्मयगणैः स्वाहा। इदम् आदित्यगणेभ्यो इदं नमः। ॐ उदनादित्य किर्मिहन्तुरश्मिभिः ये अन्तः किर्मयगणैः स्वाहा। इदम् आदित्यगणेभ्यो इदं नमः। ओमुद्यनादित्यः किर्मिणः सुरश्मिभिः ये अन्तः किर्मयो गणे स्वाहा। इदम् आदित्य गणेभ्यो इदं नमः। क्रोध निवारण मंत्र। ओम शीर्षकं शीर्षमयं कर्णवसुलं निलोहितं सर्वं शीर्षण्णते रोग वहिर्यन्त्रमन्नामहे वहिर्यन्त्रामहे स्वाहा। इदं सूर्याय नमः। ओम शीर्षकं शीर्षमयं कर्णं सुलं निलोहितं सर्वं शीर्षण्णते रोगं बहिर्यन्त्रामहे स्वाहा। इदं सूर्याय नमः। ओम शीर्षकं शीर्षमयं कर्णसुलं निलोहितं सर्वं शीर्षण्णते रोगं बहिर्यन्त्रामहे इदं सूर्याय नमः। सुरक्षा मंत्र। ओम अग्ने वैश्वानरेश्वरमा देवे पाहि स्वाहा स्वाहा। इदं वैश्वानराय नमः। ओम अग्ने वैश्वानरेश्वरमा देवे पाहि स्वाहा स्वाहा। इदं वैश्वानराय नमः। ओम अग्ने वैश्वानरेश्वरमा देवे पाहि स्वाहा स्वाहा। इदं वैश्वानराय नमः। ଏଥର ପୂର୍ଣ୍ଣାହୁତି ପାଇଁ ଆମେ ପ୍ରସ୍ତୁତ ହେବା। ଯଦି ଆପଣଙ୍କ ପାଖରେ ଗୁଆ ଉପଲବ୍ଧ ଅଛି, ଯଦି କିଛି ନ ଅଛି, ସାଙ୍କଲ୍ୟରେ ମଧ୍ୟ ଆମେ ପୂର୍ଣ୍ଣାହୁତି କରିପାରିବା। ସମସ୍ତେ ଗୁଆ ଯଦି ନାହିଁ ତାହେଲେ ପୂର୍ଣ୍ଣାହୁତି କରିଦେବା। କଣ କରୁଛନ୍ତି ଭାଇ? ଠିଆ ହେଇଯାଆନ୍ତୁ ସମସ୍ତେ। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम पूर्णादर्वी परापदः पुनरापद वर्षेव विक्रीणावाहि सतक्रतु वै पूर्णगुं स्वाहा। ओम सर्वं वै पूर्णगुं स्वाहा। ओम वशो पवित्रमसि सतधारं वशो पवित्रमसि सहस्रधारं देवस्वा सविता पुनातु वसो पवित्रेण सतधारेण सुत्वा कामदुःखः स्वाहा। आरती ପାଇଁ ପ୍ରସ୍ତୁତ ହେବା। ବଢିଆ ହେଲା ଆଜି। ପାଣି ପୁଲେଇ ଦେବେ ଟିକେ ଗଲେ। ଟିକେ ପାଣି ପୁଲେଇ ଦେବେ ଭାଇ, ହେଲା। ଏଥର ସମସ୍ତେ ପ୍ରସ୍ତୁତ ହେବା। ॐ ब्रह्मवेदान्तविदोवदन्ति परं प्रधानं पुरुषं तथान्ये ईशोऽसतिकालेश्वरं वा तस्मै नमो विघ्नविनाशनाय। ॐ ब्रह्मा वरुणेन्द्र रुद्र मरुतः सुन्वन्ति दिव्यैः स्तवैः वेदैः शाङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः। ध्यानाय स्थितगतेन मनसा पश्यन्ति यं योगिनो यस्यां तन्न विदुः सुरासुरगणाः। देवाय तस्मै नमः, देवाय तस्मै नमः। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा त्रिचरणविन्दे। भवं भवानी सहितं नमामि। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुः च सखा त्वमेव द्रविणं त्वमेव त्वमेव सर्वं मम देव देव त्वमेव सर्वं मम देव देव। ॐ निस्तुता मया वरुणा वेदमाता प्रचोदयन्तां पावमानी द्विजानाम् आयुः प्राणं प्रजां पशुं कीर्तिं द्रविणं ब्रह्मवर्चसं मयं दत्त्वा ରଜତ ବ୍ରହ୍ମରୂପଣ୍ୟ। ସମସ୍ତେ ଆରତି ନିଅନ୍ତୁ। ଓಂ ଭୂର୍ଭୁବଃ ସ୍ୱଃ ତତ୍ସବିତୁର୍ବରେଣ୍ୟं ଭର୍ଗୋ ଦେବସ୍ୟ ଧୀମହି ଧିୟୋ ୟୋ ନଃ ପ୍ରଚୋଦୟାत्। ଶାନ୍ତି ପାଠ କରିବା। ଶାନ୍ତି ଅଭିସିଞ୍ଚନମ୍। ଏଥର ଶାନ୍ତି ଅଭିସିଞ୍ଚନ ପାଇଁ ଆପଣଙ୍କ ପାଖରେ ଯଦି ଜଳ ଉପଲବ୍ଧ ଅଛି, ତାହେଲେ ସେଇଥିରେ ଗୋଟେ ଫୁଲ ରଖିକିରି ଶାନ୍ତି ଅଭିସିଞ୍ଚନ କରନ୍ତୁ। ॐ द्यौः शान्ति अन्तरिक्षगं शान्तिः पृथिवी शान्तिरापः शान्ति ओषधयः शान्तिः वनस्पतयः शान्तिर्देवाः शान्तिर्ब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः शान्तिरेव। ॐ शान्ति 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 सर्वारिष्टसु शान्तिर्भवतु। ସୂର୍ଯ୍ୟାର୍ଘ୍ୟଦାନम्। ଏଥର ଆମେ ସୂର୍ଯ୍ୟକୁ ଅର୍ଘ୍ୟ ଦେବା, ଜଳ ଦେଇକିରି ସୂର୍ଯ୍ୟ ପାଖକୁ ବାହାରନ୍ତୁ। ॐ सूर्यदेव सहस्रांशु तेजोदासे जगत्पते अनुकम्पये माभस्या गृहाणार्घ्यं दिवाकर। ॐ सूर्याय नमः, आदित्याय नमः, भास्कराय नमः। प्रदक्षिणा। ॐ यानि कानि च पापानि ज्ञाताज्ञातकृतानि च तानि सर्वाणि नश्यन्ति प्रदक्षिणा पदे पदे प्रदक्षिणा पदे पदे। ବିସର୍ଜନମ୍। ଏଠାରୁ ଆମେ ଦେବତାଙ୍କୁ ବିସର୍ଜନ କରିବା। ହାତରେ ଟିକେ ଜଳ ନେଇକିରି ଦେବତାମାନଙ୍କୁ ବିସର୍ଜନ କରିବା। ॐ यान्तु देवगणाः सर्वे पूजामानाय मामके इष्टकामसमृद्धार्थं पुनरागमनाय च पुनरागमनाय च। बोले भगवान की, वेद भगवान की, सनातन धर्म की, भारत माता की, भारतीय संस्कृति की, धर्म की, अधर्म का, राजनीति, विश्व का, हमारे लिए का योजना, हमारे नेपाल से संकल्प। बोले महाकाल की। वंदे वेद मातरम, वंदे देव मातरम, वंदे विश्व मातरम, वंदे गौ मातरम। ओम हर हर महादेव। ओम शांति शांति। ବର୍ତ୍ତମାନ ସମସ୍ତଙ୍କର ମାଇକ୍ରୋଫୋନ ଅନ୍ କରାଯାଇଛି। ଯାହାର ଯାହା ପ୍ରତିକ୍ରିୟା ରହିଲା ସେ ବର୍ତ୍ତମାନ କହିପାରିବେ। ପୁନରାଗମନ।